इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः परमानन्द झा। प्रथमं मुख्य वार्ताः। भारत अमेरिका देशौ पुनः सबलम् उक्तवन्तौ यत् देशद्वयस्य निकटतरा सहभागिता हिन्द प्रशान्त क्षेत्रे ततः बहिः च सुरक्षां समृद्धिं च सबलीकरिष्यति। पश्चिम बंगाले, असम प्रदेशे, तमिलनाडौ, केरलेषु, पुद्दचेरीषु च भावि विधानसभा निर्वाचनार्थं विभिन्नानां राजनैतिक वृन्दानां प्रचाराभियानानि सम्प्रति तीव्रतां गतानि। गृहमन्त्रालयः सकलानि राज्यानि केन्द्रशासित प्रदेशान् च निर्दिष्टवान् यत् तैः कोविड संक्रमणस्य निरोधाय आवश्यकाः समुपायाः दृढतया प्रवर्तनीयाः। अपि च अहमदाबादस्थे नरेन्द्र मोदी क्रीडा प्रांगणे गतरात्रौ सम्पन्ने पञ्चमे अन्तिमे च विंशति प्रतिविंशति क्षेप चक्रीय क्रिकेट द्वन्द्वे भारतेन इंग्लैण्डं 36 धावनांकैः पराजितम्। प्रिया श्रोतारः, कोरोना महामारीं विरुध्य देशः एकता भावनया युध्यते। भवन्तः अपि अस्माभिः सह सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुख आवरणं सन्धारयन्तु, सामाजिक दूरतां पालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु, औषधम् अपि सावधानता अपि। इदानीं वार्ताः विस्तरेण। भारत अमेरिका देशौ पुनः सबलम् उक्तवन्तौ यत् देशद्वयस्य निकटतरा सहभागिता हिन्द प्रशान्त क्षेत्रे ततः बहिश्च सुरक्षां समृद्धिं च सबलीकरिष्यति। अमेरिकायाः रक्षामन्त्रिणा लॉयड ऑस्टिनेन सह सम्भाषणात् अनन्तरं संयुक्त वार्ताहर सम्मेलनं सम्बोधयन् रक्षामन्त्री राजनाथ सिंहः उक्तवान् यद् अस्मिन् हिन्द प्रशान्त क्षेत्रे समेषां कृते सुरक्षायाः विकासस्य च सुनिश्चयनं भारतस्य सागर नीतेः अनुरूपम् एव अस्ति। स्वीय वक्तव्ये ऑस्टिनः उक्तवान् यत् तीव्रगत्या परिवर्तमाने साम्प्रतिके अन्ताराष्ट्रिय परिवेशे भारतम् अमेरिकायाः कृते एकं महत्वपूर्णं सहभागी राष्ट्रम् अस्ति। पश्चिम बंगाल, असम प्रदेश, तमिलनाडु, केरल, पुद्दचेरीषु भावि विधानसभा निर्वाचनार्थं विभिन्नानां राजनैतिक वृन्दानां प्रचाराभियानानि सम्प्रति तीव्रतां गतानि। पश्चिम बंगाले प्रथम चरणात्मकं मतदानं सम्प्रति निकटतरम् अलक्ष्य प्रमुख दलानां मध्ये परस्परं आरोप प्रत्यारोपाः प्रवृद्धाः दृश्यन्ते। असम प्रदेशे अद्य प्रधानमन्त्री श्रीनरेन्द्र मोदी बोकाखाट क्षेत्रं गत्वा तत्र जनसभां सम्बोधयिष्यति। अपरतः कांग्रेस दलस्य वरिष्ठा नेत्री प्रियंका गांधी वाड्रा अपि ऊर्ध्व असम क्षेत्रेष् तिस्रः जनसभाः उद्बोधयिष्यति। गृहमन्त्रालयः सकलानि राज्यानि केन्द्रशासित प्रदेशान् च निर्दिष्टवान् यत् तैः कोविड संक्रमणस्य निरोधाय आवश्यकाः उपायाः दृढतया प्रवर्तनीयाः। राज्यानां मुख्य सचिवेभ्यः केन्द्रशासित प्रदेशानां प्रशासकेभ्यः च सद्यः लिखिते पत्रे केन्द्रीय गृह सचिवः अजय कुमार भल्ला स्पष्टीकृतवान् यत् कोविड संक्रमण प्रकरणेष् पुनः दृश्यमानां वृद्धिम् अभिलक्ष्य नियमानां कठोरतया अनुपालनं परमम् आवश्यकं संजातम् अस्ति। गुजराते अहमदाबाद नगरस्थे नरेन्द्र मोदी क्रीडा प्रांगणे गतरात्रौ सम्पन्ने पञ्चमे अन्तिमे च विंशति प्रतिविंशति क्षेप चक्रीय क्रिकेट द्वन्द्वे भारतेन इंग्लैण्डं 36 धावनांकैः पराजितम्। प्रियाः श्रोतारः, संस्कृत जगतः सम्बद्धैः विभिन्नैः क्रियाकलापैः संवलितस्य संस्कृत साप्ताहिकी इति विशिष्ट कार्यक्रमस्य प्रसारणम् आकाशवाण्याः एफएम गोल्ड प्रवाहिकातः अद्य पुनः पूर्वाह्णे 20 कलोत्तर 11 वादने भविष्यति इति वार्ताः।